ॐ अग्निसप्तिं वाजं भरं ददात्यग्निर्वीरं श्रुत्यं कर्मनिष्ठाम् अग्निरोदसी विचरः समज्जनग्निर्नारीं वीरकुक्षिं पुरन्धिम् अग्निरप्नसः समिधस्तु भद्राग्निर्महीरोदसी आविवेश अग्निरेकं चोतयः समस्वग्निर्भिद्राणि दयते पुरूणि अग्निर्हत्यं जरदः कर्णमावग्निरद्भयो निरदः जरूथम् अग्निरत्रिं घर्म उरुष्यतन्तरग्निर्नृमेधं प्रजयाः सृजत्सम् अग्निर्धाद्रविणं वीरपेक्ष अग्निर्ऋषिं यः सहस्राः सनोति अग्निर्दिवि हव्यमातादानाग्निर्धामानि विभृता पुरुत्र अग्निर्मुक्ताय ऋषयो विह्वयन्तेऽग्निं नरो यावनिबाधिता सह अग्निं वयो अन्तरिक्षे पतन्तोऽग्नि सहस्रा पर्याति गोनाम् अग्निं विष ईळते मानुषीर्या अग्निं मनुषो नगुषो विजाताः अग्निर्गान्धर्वीं पत्याः मृतस्याग्निर्गौयूतिर्घृत आनिषत्था अग्नये ब्रह्म ऋभवस्ततक्षुरग्निं महाम ओचामा सुवृक्तिम् अग्ने प्रावचरितारं याविष्ठाग्ने महि द्रविणमा यजस्व। ॐ शान्ति शान्ति शान्तिः। ॐ।